अथ स्वस्तिवाचनमन्त्रः। ॐ मानो भद्राः क्रतवो जन्तु पुष्गतो दब्धाशो अपरीतास उद्भिदः देवानो जथा सदमिद्व्रीधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमातृजुयतां देवाना गुङ्गरातिरभिनो निवर्ततां देवानां सख्यमुपसेदिमा वयं देवा न आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमसरिधं अर्जमणं वरुणगुं सोममस्विना सरस्वतीनः शुभगामयस्कर्त तन्नो वातो मयो भुवातु भेखजन् तन्माता पृथिवी तत्पिताध्योः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतन्धिष्ण्याजुवं तमीशानं जगतस्तस्थुखस्पतिं धियं जिन्वमवसेहुमहे वयं पूखानो जथा वेदसामसद्वृधे रक्षिता पायुर्दब्धः स्वस्ताये स्वस्ति न इन्द्रो वृद्धसरवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रीखदश्वा मारुतः पृश्निमातरः शुभं जावानो विदथे खुजग्मयः अग्निजिह्वा मानवः शूरचक्षसो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम क्षभृज्जतराः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभृभ्यसे महिदे वहितं जदायुः शतमिन्नु शरदो अन्ति देवा जतरानश्चक्राजरसन्तनूनां पुतरासो जतरपितरो भवन्ति मानो मध्यारी रिखतायुर्गन्तोः अतितृतीयौरदितिरन्तरिक्षमादित्रिमाता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितृजातमदितृजानित्वं द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रन्तन्न आशुव गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमाजासि गर्भधम्म अम्बे अम्बिके अम्बालिके नमानयति कश्चन ससस्त्यस्वकः शुभधरिकां तां पीलवासिनीम्। ॐ सुशान्तिर्भवतु।